இது அவ்யங்கம் अपि चारुचित्राणि काव्यं व्यङ्ग्यरहितमस्ति परन्तु चारु वर्तते चित्रकाव्यम् इति तृतीयं काव्यम् उक्तं। तच्च तृतीयं काव्यं त्रिविधमस्ति शब्दचित्रम् अर्थचित्रम् उभयचित्रम् इति। तत्र शब्दचित्रं यथा नवपलाशपलाशवनं पुरः पुडपरागपरागतपङ्कजं मुदुलतान्तलतान्तमवपयत् स सुरभिं सुरभिं सुमनोहरैः। नवपलाशपलाशवनं पुरः पलाशवृक्षाणां पलाशवनं पुरः स्फुरत् स्फुटपरागपरागतपङ्कजं स्फुटपरागेन परागतपङ्कजं वर्तते। नाम पलाशवनं तत्र विद्यमानपरागेन परागः नाम धूसरः उच्यते मकरन्दः तेन परागतपङ्कजं पङ्कजस्य किं शोभा दूरीकृता वर्तते। तादृशं मृदुलतान्तलतान्तं मृदुलता लतान्तलतान्तं मृदुलं नाम मार्दवं मृदुलतान्तलतान्तं मृदुलम् अतीव मृदु मार्दवयुक्त अन्तयुक्तं यत् लतान्तमस्ति लतायाः अन्तिमभागः तादृशं तद् वनं ससुरभिं सुरभिं सुमनोभरैः अलोकयते। सुमनोभरैः सुरभिं नाम पुष्पभारैः सुगन्धयुक्तः ससुरभिं नाम सुरभिः अत्र पशुः अथवा वायुः तादृश ससुरभिं सुरभिं सः अलोकयत्। सुरभिशब्दस्य द्वितीयार्थः वसन्तम् इत्यर्थः क्रियते। तर्हि सः सुरभिं ससुरभिं न सुगन्धयुक्तं सुरभिं सः अलोकयत्। तथा च इदानीं वर्णनं वसन्तकालस्य वर्तते। अर्थः ज्ञायतां न वा ज्ञायतां परन्तु पठनकाले शब्दस्य किञ्चित् तथा वैचित्र्यमस्ति। शब्दालङ्कारे यमकम् इति उच्यते। तर्हि पलाशपलाश सुरभि सुरभि एवं लतान्तलतान्त इति तादृशपदैः अत्र शब्दचमत्कारः वर्तते। पठितॄणां श्रोतॄणां शब्देनैव आह्लादः जायते, शब्दश्रवणमात्रेण आह्लादः जायते इति कृत्वा अत्र एवमर्थः कृतः। मृदुलतान्त इत्यत्र कोमला तान्ता म्लाना इति तान्तः इत्यस्य म्लानत्वं मृदुलतान्तलतान्तम्। इदानीं किम् अतीव मृदुत्वमस्ति इति कृत्वा लतानाम् अन्तिमभागे किञ्चित् म्लानता दृश्यते। तादृश पलाशवनं सः अलोकयत् इति तादृशः नैषधीयप्रत्ययम् इति मन्यते। अस्तु, एवमेव अर्थचित्रं यथा अर्थालङ्कारविषये उच्यते। सच्छिन्नमूलः क्षतजेन रेणुः तस्योपरिष्टात् पवनावधूतः अङ्गारशेषस्य उदासनस्य पूर्वस्थो धूम इव आबुभासे। छिन्नमूलः क्षतजेन रेणुः तस्य उपरिष्टात् पवनावधूतः। छिन्नमूलः क्षतजेन अजस्य अजः रघुवंशेदं पद्यम् अजसङ्ग्रामवर्णनं कृतमस्ति। अजस्य सङ्ग्रामभूमिः कथमासीत् तत्र कथं धूलयः धूलिः रेणुः इति एकपदेन एकवचनेन अत्र निर्देशकृतः। धूलिः अथवा रेणुः कथमासीत् सः क्षतजेन छिन्नमूलः उपरिष्टात् आगतः सः रेणुः
रेणुः अत्र जात्यैकवचनम् इति न्यायः उच्यते। नाम जात्या जातौ सति जात्याम् एकवचनप्रयोगः क्रियते। सर्वे जनाः इति वा भवतु, समस्तलोकः एवम् उच्यते चेदपि समस्तजनाः इत्युक्ते सर्वेपि जनाः इत्येव। तर्हि जनजात्या तत्र एकवचनप्रयोगे दोषो नास्ति। अत्रापि रेणुः नाम एकः रेणुः उपरि आगतः इति न, युद्धभूमौ रेणवः इत्यर्थः स्वीकार्यः। सः रेणुः छिन्नमूलः वर्तते, नाम भूप्रदेशात् तस्य सम्बन्धः इदानीं छिन्नः वर्तते क्षतजेन, कारणं रक्तेन। तथा च इदानीं भूमौ रक्तप्रवाहः जातः, तदुपरि इदानीं रेणवः भूमौ उत्थिताः, नाम भूमेः उत्थिताः रेणवः उपरि आगच्छन्तः सन्ति, परन्तु अधस्तात् रेणूनाम् अधोभागे तावत् भूमिः न दृश्यते। तथा अत्र सङ्ग्रामभूमौ केवलं रक्तप्रवाहः दृश्यते। तर्हि सः रेणुः क्षतजेन छिन्नमूलः, रक्तेन मूलसम्बन्धरहितो जातः। तस्य उपरिष्टात्, तस्य रेणोः उपरिष्टात् पवनावधूतः, नाम तस्य पदेन क्षतजस्य रक्तस्य उपरि, तस्य क्षतजस्य उपरिष्टात् पवनावधूतः रेणुः, पवनेन अवधूतः उत्थापितः रेणुः उपरि उपरि आगच्छति। तावदेव अयं विषयः। भूमौ उत्थितः रेणुः इदानीं मध्ये रक्तप्रवाहो जातः, तदुपरिष्टात् इदानीं रेणूनाम् उपरि गमनं तु दृश्यते। तत्र कारणम् उच्यते पवनावधूतः, तत्र वायुः वाति, तेन कारणेन इदानीं रेणुः उपरि उपरि आगच्छति। अयं सङ्ग्रामभूमेः विषयः। तत्र कविना एवम् उच्यते, अङ्गारशेषस्य उदासनस्य पूर्वोत्थितो धूम इव आभासे। अङ्गारशेषस्य उदासनस्य, अङ्गारशेषस्य नाम अङ्गारमेव इदानीं शेषः वर्तते, नाम न ज्वलति। अङ्गारशेषः इत्युक्ते कट्टैल नेरुपु न ज्वलति, ज्वाला तु न दृश्यते, परन्तु अङ्गारे तु अग्निः वर्तते। तर्हि सः अग्निः तावत् ज्वालारहितः स्यात्। तर्हि अङ्गारशेषस्य उदासनस्य, तत्र विद्यमानस्य उदासनस्य पूर्वोत्थितः धूमः इव, पूर्वतः धूमः ज्वालासमये धूमः स्यात्, अतः इदानीं पूर्वं यः धूमः उत्थितः तस्मात् अङ्गारशेषात् सः धूमः इव अयं रेणुः उद्भासे। तथा च अत्र अङ्गारशेषभूतस्य उदासनस्य एवं क्षतजेन आच्छाद्यस्य सङ्ग्रामस्थलस्य च सादृश्यम्। तदनन्तरं तस्मात् उपरिष्टात् आगतः यः रेणुः, सः रेणुः केन सह किं सम्बध्यते, उन्मीयते, धूमेन सह उन्मीयते। अतः अत्र किम् अङ्गारात् पूर्वोत्थितः धूमः यथा स्यात् तद्वत् अत्र क्षतजेन छिन्नमूलः अयं रेणुः उद्भासे इति। तर्हि अत्र श्लोकपठनकाले तावत् चमत्कारः नास्ति। तच्छिन्नमूलः क्षतजेन रेणुः तस्योपरिष्टात् पवनावधूतः इत्यत्र, परन्तु अर्थः यदा ज्ञायते तदानीम् अर्थे अलङ्कारः अस्ति इति कृत्वा अर्थचित्रम्। अनन्तरम् उभयचित्रम् इति किञ्चित् उच्यते। नाम शब्दोऽपि अत्र चमत्कारकारी वर्तते, अर्थः अपि आह्लादकरः। राहः कल्याणं वितरतु सवः कल्पविरमे विनुर्धुन्वन्नौदन्पतम् उदकम् उद्वहत् पुराघात नृत्यत् कुलशिखरिगूढ प्रविरुधत् शिलाकोटिस्फोटस्फुटगणितमाङ्गल्यपरः। वराहः वः कल्याणं वितरतु, वराहस्वामी इति भूवराहः इति भगवद् अवतारः। तर्हि तादृश वराहमूर्तिः वः कल्याणं वितरतु, मङ्गलं ददातु। सः कीदृशः? कल्पविरमे विनिर्धुन्वन् औगन्वतम् उदकम् उर्वीमुदवहतु। कल्पकालस्य अन्तिमभागे नाम सृष्टिकालस्य आरम्भे यः वराहमूर्तिः औदन्वतम् उदकं विनिर्धुन्वन्, औदन्वतम् उदन्वान् नाम उदन्वान्
सहस्रनामे आरम्भ्याम् औदन्वतम् उदकम् सागर जलम हित्वा विनिर्धुन्वन् सः किं कृतवान् पूर्वीम् उदवहत् भूमिम् उत् अवहत् उत् नाम अत्र उपरि अवहत् धृतवान् कथं तदानीं सः एवम् उपरिष्टात् पतित्वा खलु सागरे पतित्वा तस्मात् सागरात् भूमिम् उपरि आनीतवान् पतनकाले वराहः कथम् आसीत् पुराघातप्रविरुटच्छिलाकोटिस्फोटस्फुटघटितमाङ्गल्यपरहः सः वराहः तस्य पतनकाले एव वाद्यघोषः श्रुतः सः वाद्यघोषः कस्मात् उत्पन्नः पुराघात भगवतः वराहमूर्तेः चत्वारः पादाः भवन्ति तर्हि तत्र पुरः भवन्ति फलम् सो पुराघात तृप्यते उपरिष्टात् ब्रह्मलोकात् पतितः तो आकाशात् तर्हि ब्रह्मलोकात् पतितः सः इति कृत्वा तस्मात् आगच्छति चेत् इतोपि वेगः स्यात् तर्हि इदानीं वेगे तस्य पुर आघातेन आघातो नाम अडि तस्य तस्मात् कारणात् तृप्यत् कुलशिखरि कूट तृप्यत् त्रोटः जातः भेदः भिन्नं वर्तते तादृश कुलशिखरि कूटः कुलशिखरि शिखरि नाम पर्वतः तर्हि कुलपर्वतः कुलाचलाः इति ये वर्तन्ते तेषां कूटप्रविरुद्धत् कूटः नाम शिखरं तत्र प्रविरुद्धत् शिलाकोटिस्फोट एतेषां भगवतः पादानां सम्बन्धः आघातः यदा जातः तदानीम् अग्रभागे विद्यमान शिलाः स्फोटं प्राप्ताः பொடக்கிறதெல்லாம் அப்படி பிரவிலுட்டத் சிலாகோட்டி ஸ்போட அப்படி அடிச்சதுனால என்னாச்சு மேலே உள்ள அந்த பாறைகள்லாம் அப்படியே உருள்றது சாதாரண பாறைகள் எல்லாம் பெரிய பெரிய பாறை இருந்தது இந்த குலசிகரிங்கனால குலாச்சலம் அப்படிங்கிறது ரொம்ப பெருசுன்னு வர்ணிக்கிற புராணங்கள்லாம் இப்போ சூரியனுடைய கதியே அதை தாண்டி போகாதுன்னு படிச்சிருப்பே இல்லையா சூரியன் பஷ்யானாம் அப்படின்னா ஸோ அந்த மலையினுடைய அந்த பக்கத்துல சூரிய ஒளியே கிடையாது அதனால அசூரியம் பஸ்யாகான்னே பேரு அப்படின்னா என்ன அர்த்தம் சூரியன் நம்ம எந்த டிஸ்டன்ஸ் பார்க்குறோமோ அந்த அளவுக்கு இந்த பூமி சுற்றி குலாச்சலங்கள் சீமா எல்லையில் இருக்கக்கூடிய மலைகளாக இருக்குன்னு சொல்றா அதனால அதுக்குள்ளதான் சூரிய சஞ்சாரம் இருக்கு அப்படின்னு புராணங்கள்ல ஸோ அதை அப்படியே எடுத்து நம்ம பண்ணுவோம் இப்போ சயின்டிஃபிக்காலாம் யோசிக்கூடாது இப்போ புராணத்துல இன்னொரு விஷயம் இருக்கு அந்த குலாச்சலங்கள்னு 7 குலாச்சலங்கள்னு அந்த குலாச்சலங்கள்ல என்ன பண்றாரு அவர் குதிக்கும் பொழுது சுவாமி அவருடைய கால் குளம்படிப்பட்டு அந்த கல்லெல்லாம் உருள்றது அப்போ குலாச்சலங்களுடைய ஒவ்வொரு பாறையும் எவ்வளவு பெருசா இருக்கும் அந்த பாறைகள்லாம் உருள அதிலிருந்து ஏற்படக்கூடிய குடகடித மாங்கல்ய படகா தேனயா சப்தா உற்பன்னா ஏவ இதானிம் மங்களவாத்திய கோஷா महान् महत्कार्यं क्रियते महान् कोलाहलः भवति तस्मात् इदानीं मङ्गलपडहत्वं शिलास्फोटानां वर्तते तादृश माङ्गल्यपडहः यः वराहः माङ्गल्यपडः युक्तः नाम तादृशवाद्यघोषयुक्तः यः वराहः सः वः पातु तर्हि अत्र शब्दालङ्कारोऽपि अस्ति उत्तरार्धे तावत् शब्दालङ्कुराघातशिखरिकोटप्रविडच्छिलाकोटिस्फोट इति शब्दालङ्कारः अपि वर्तते एवम् अर्थालङ्कारोऽपि वर्तते कः अर्थालङ्कारः पूर्वस्मिन् श्लोके तावत् किं पुमा नास्ति उत्प्रेक्षा वर्तते युवाबभासि किं रक्तस्य धूमो वा अग्नेः धूमो वा इति उत्प्रेक्षालङ्कारः पूर्वस्मिन् श्लोके अस्मिन् श्लोके कः अलङ्कारः मङ्गलप्रहः उच्यते खलु तर्हि घोषः सामान्यतया शिलानां पतनेन शब्दः जायते सः एव मङ्गलवाद्यघोषः इति रूपकं कृतम् इति तत्र शब्दालङ्कारोऽपि वर्तते अर्थालङ्कारोऽपि अस्ति तथा च इदम् उभयचित्रम् इति वर्तते तदेवं त्रिविधे ध्वनिगुणीभूतबिङ्गयोः अन्यत्र अस्माभिः प्रपञ्चः कृतः एवं त्रिविधे काव्ये ध्वनिगुणीभूतबिङ्गयोः अन्यत्र एतद् भिन्ने नाम चित्रकाव्ये अस्माभिः प्रपञ्चः कृतः अत्र विचारः क्रियते प्रपञ्चः विस्तारः क्रियते चित्रकाव्ये विस्तारः क्रियते तत्रापि
शब्दचित्रस्य प्रायः नीरसत्वात् नीरसं नाम अत्र कः रसः इति नीरसः नाम स्वारस्यं नास्ति विचारयोग्यता नास्ति अतः नीरसत्वात् अत्यन्तं तद् आद्रियन्ते कवयः न अत्यन्तं तद् आद्रियन्ते कवयः शब्दालङ्कारं न आदरय किं स्वकीय आदरं न प्रदर्शयन्ति शब्दालङ्कारेषु न वा तत्र विचारणीयम् अतीव उपलभ्यते अथवा स्वारस्यमस्तु न वा विचारस्य विषयः अयं भवतु इदानीं वाक्यविचारः क्रियते वाक्यार्थविचारः किं तत्र स्वारस्यमस्ति वा स्वारस्यमपि नाम एवं विचारं कृत्वा अस्माभिः आनन्दः अनुभूयते वा किमपि नास्ति तेषां तु कदाचित् आनन्दः स्यात् परन्तु सामाजिकानां सामान्यजनानां तावत् तत्र आस्वादः न भवेत् परन्तु कुतः विचारः क्रियते विचारणीयत्वं तत्र अस्ति विचारः कर्तव्यः अस्माभिः उच्यते खलु अहङ्कारे समर्थनीयः स्यात् तस्य कावलीनं समर्थनं तर्हि समर्थनीयत्वं तत्र अस्ति चेत् समर्थनं कर्तव्यं भवति तर्हि तत्र विचारः क्रियते अत्र कुतः एवं शब्दप्रयुक्तः अथवा अस्य सूत्रस्य कः अर्थः इति विचारः क्रियते तावता तेषां विचारत्वं तत्र विचारयोग्यत्वं योग्यता तु वर्तते इति कृत्वा विचारः कर्तव्यः तदपि अत्र नास्ति न वा तत्र विचारणीयम् अतीव उपलभ्यते अस्ति ईषदिव अस्ति परन्तु अतीव नास्ति इति कृत्वा शब्दचित्रान् समपहाय शब्दालङ्कारं परित्यज्य केवलम् अर्थचित्रमीमांसा प्रसन्नविस्तीर्णः प्रस्तूयते अतीव प्रसन्नरूपेण कर्तव्यम् इति कृत्वा अतीव विस्तृता जाता इयं चित्रमीमांसा अर्थचित्रमीमांसा तावत् प्रसन्नविस्तीर्णा प्रसन्ना च सा विस्तीर्णा च इत्यपि भवेत् प्रसन्ना भवति स्पष्टं भवेत् एवं किञ्चित् विस्तीर्णापि वर्तते तादृशी चित्रमीमांसा अर्थचित्रमीमांसा मया अत्र प्रारभ्यते चिन्त्येत् चित्रवर्गे प्रदर्शयोः लक्ष्यलक्षणयोः प्राचीनानामेव श्लोकाः प्रायेण लिख्यन्ते एवं शब्दः किं तैः शब्दः क्रियते चिन्त्ये अत्र चित्रवर्गे नाम अर्थालङ्कारे चिन्त्ये नाम विचारणीये प्रदर्शयोः अवश्यं लक्ष्यं लक्षणं च प्रदर्शनीयं भवति प्रदर्श्यं वर्तते लक्ष्यम् अथवा लक्षणं च द्वयोः प्रदर्शयोः लक्ष्यलक्षणयोः अवश्यं प्रदर्शनीययोः इत्यर्थः तादृशलक्ष्यलक्षणयोः प्राचीनानामेव श्लोकाः प्रायेण लिख्यन्ते अतः मया नूतनतया श्लोकाः न निर्मीयन्ते प्राचीनैः ये श्लोकाः उदाहरणरूपेण वा लक्षणरूपेण वा दत्ताः ते एव श्लोकाः अत्र स्वीक्रियन्ते इति उक्त्वा अर्थः करोति इति इदानीं केवलम् उपोद्घातः कृतः इतः परं चित्रमीमांसायाः प्रधानविषयः तत्र उपमानिरूपणम् उपमैका शैलोषी सम्प्राप्य चित्रभूमिका भेदानि रञ्जयति काव्यरङ्गे नृत्यन्ति तद्विदां चेतः उपमा एका शैलोषी शैलोषी नाम नटनकर्त्री नाट्यकर्त्री शैलोषी नाम डान्सर् अथवा तर्हि उपमा एका शैलोषी डान्सर् कृते सम्यक् भवति किम् आक्ट्रेस् अभिनयकर्त्री तर्हि अत्र नाम अत्र कारणम् उच्यते नाम अनेके अलङ्काराः भवन्ति खलु कुतः सर्वैः उपमा एव स्वीक्रियते प्रथमं तावत् उपमायाः लक्षणम् आरभ्यते तर्हि कुतः उपमायाः तादृशवैशिष्ट्यं तत्र किञ्चित् कारणमस्ति इति अत्र उच्यते शैलूषी एका उपमा इयमेव शैलूषी उपमा एव एका शैलूषी सा किं करोति चित्रभूमिकाभेदान् सम्प्राप्ता चित्रभूमिकाभेदा भूमिका नाम तत्र भिन्नभिन्नकथापात्रविषयान् स्वीकृत्य काव्यरङ्गे रञ्जयति काव्यरङ्गे काव्य नाम रङ्गे स्टेज् मध्ये सा रञ्जयति कान् रञ्जयति तद्विदां चेतः ये तावत् काव्यविषयं जानन्ति तेषां तादृशसहृदयानां चेतः इयं शैलोषी रञ्जयति कथं रञ्जयति नृत्यन्ति तत्र स्वकीयनर्तनेन सा रञ्जयति इति भिन्नभिन्नवेषं धृत्वा भिन्नभिन्नस्थले नाम अथवा काव्यरङ्गे काव्यरूपरङ्गस्थले इयं शैलूषी उपमा शैलूषी तद्विदां चेतः सहृदयानाम् आलङ्कारिकाणां चित्तं सन्तोषयति तत् कथं तन्द्रैव मुखम् इति सादृश्यवर्णनं तावत् उपमा उपमायाः शैलूषीत्वं कुतः
इति यत्र निरूप्यते चन्द्रैव मुखम् इति सादृश्यवर्णनमेव उपमा इति अस्माभिः उच्यते। उपमा नाम सादृश्यवर्णनं तावदेव। तर्हि सादृश्यवर्णनम् एकं स्थलं प्रदर्श्यते चन्द्र एव मुखम् इति प्रसिद्धं स्थलं प्रदर्श्यते तत्र सादृश्यवर्णनम् अस्ति चन्द्रमुखयोः। तर्हि इयम् उपमा इति उच्यते। सैव उक्तिभङ्गीभेदेन अनेक अलङ्कारभावं वदति। इयमेव उपमा सैव इति इयमेव उपमा उक्तिभङ्गीभेदेन उक्तिवैचित्र्येन अनेक अलङ्कारभावं नानाविध अलङ्कारत्वं वदति प्राप्नोति। तर्हि भिन्नभिन्नपात्रेण शैलोषी यदि आगच्छति तर्हि पूर्वं तावत् किं पात्रे आगता इदानीं तु पुत्री पात्रेण कदाचित् पत्नी पात्रेण भिन्नभिन्न नाम्ना भिन्नभिन्नपात्रेण आगच्छति खलु अभिनयकर्त्री। तद्वत् इयमपि उपमा भिन्नभिन्न अलङ्कारभावं भजते। तथा हि चन्द्रैव मुखमिव चन्द्रः इति उपमेयोपमा न वक्तव्यं खलु। अग्रे गच्छामि वा। मुखमिव इति अनन्वयः। सर्वत्रापि किमस्ति सादृश्यमस्ति। सादृश्यं खलु उपमा इति उक्तं। परन्तु किञ्चित् वैचित्र्यमपि वर्तते। अतः एव चित्रभूमिका भेदान् सम्प्राप्ता इति उच्यते। नानाविधपात्रं स्वीकृत्य सा एव आगच्छति। उपमैव इदानीं उपमेयोपमा एवम् अनन्वयः इत्यादि नाम्ना आगच्छति। मुखमिव चन्द्रः इति प्रतीकम्। चन्द्रं दृष्ट्वा मुखं स्मरामि इति स्मरणम्। अत्र सादृश्यं किमस्ति भोः कुत्र अस्ति इति शब्दः नास्ति खलु। चन्द्रं दृष्ट्वा मुखं स्मरामि चन्द्रस्य कारणं सदृशादेव मुखं स्मर्यते। सदृशत्वं तत्र विद्यते इति कृत्वा चटिति स्मरामि। नाम एते अलङ्काराः सादृश्यमूलकाः। यदि सादृश्यं तत्र कारणं नास्ति चेत् स्मृत्यामपि स्मरणालङ्कारः भवति। तत्र उच्यते खलु त्रय उदाहरणं दत्तमस्ति। सस्मारस्मरशासनः परमेश्वरः सप्तऋषीन् ज्योतिर्मयान् सप्त सस्मारस्मरशासनः चिन्तितवान्। कुतः चिन्तितवान्? हिमालयसकाशे पार्वत्याः वरणार्थं प्रेषणीयाः एते सप्त ऋषयः इति कृत्वा तेषां स्मरणं भगवता परमेश्वरेण कृतं। तत्र तावत् परमेश्वरेण स्मरणं कृतं। तस्मारस्मरशासनः इति लिखति कालिदासः। परन्तु स्मरणालङ्कारो नास्ति। कुतः? सादृश्यमूलकत्वं नास्ति। स्मरणे तावत् सादृश्यमूलकत्वं नास्ति। अतः यत्र सादृश्यमूलकत्वं वर्तते तत्रैव स्मृत्यलङ्कारः भवति, स्मरणालङ्कारः भवति। अतः अत्र तावत् तेन कारणेन अत्र उच्यते चन्द्रं दृष्ट्वा मुखं स्मरामि इत्यत्र स्मरणम् इत्यत्रापि उपमेव वर्तते आधारभूता। अनन्तरं मुखमेव चन्द्रः इति रूपकं। मुखं चन्द्रमुखम् इति उच्यते चेत् रूपकं। मुखचन्द्रेण तापश्शाम्यति इति परिणामः। परिणामः ज्ञायते वा? कथं परिणामः अत्र? मुखचन्द्रेण तापश्शाम्यति। मुखचन्द्रेण तापः शाम्यति। तापशमनम् अत्र अपेक्षते। चन्द्रेण तापशमनं भवति वा न वा? चन्द्रेण तापशमनं भवति वा न वा? तर्हि परिणामः कुत्र अस्ति? चन्द्रेण तापशमनं यदि स्यात् तर्हि परिणामः नापेक्षते खलु। मुखचन्द्रः खलु। मुखचन्द्रः नाम मुखं चन्द्र इव इति भवति वा? मुखमेव चन्द्रः इति मुखचन्द्रः। चन्द्रस्य खलु इदानीं प्राधान्यमस्ति। मुखमिव सादृश सामान्यतया तापशमनं कस्य चन्द्रस्य भवति वा? तर्हि मुखचन्द्रः इत्यत्र कथं समासः? मुखमेव चन्द्रः वा? मुखमेव चन्द्रः। तर्हि मुखमेव चन्द्रः इत्युक्ते चन्द्रस्य प्राधान्यं वा मुखस्य प्राधान्यं?
चन्द्रः इत्युक्ते मुखस्य एव भवति वा? कथं? मुखचन्द्रेण तत्रैव भोः इदानीं तापसमणत्वं त्यज्यताम् इदानीं मुखचन्द्रः इत्युक्ते कथं विग्रहवाक्यं वक्तव्यं? मुखमिव चन्द्रः इति वा मुखं चन्द्र इव इति वा? मुखं चन्द्र इव इति वक्तव्यं वा? तत्र तत्र तद् ज्ञायते चेदेव परिणामः अत्र आगच्छति वा न वा इति ज्ञायते। किं मूल्यान्ते पठितुं खलु दृगब्जेन वीक्षते मदिरेक्षणा तदेव खलु उदाहरणम् अत्र दृगब्जेन वीक्षते इति उक्तम्। तर्हि अब्जेन वीक्षते इति अर्थः कृतः अब्जस्य वीक्षणरूपकाव्ये उपयोगितं नास्ति इति कृत्वा अब्जपदं दृग्रूपेण परिणतिं प्राप्नोति इति विषयः अत्र समाप्तः। एवम् अत्र कथं परिणामः तत्र किं तर्हि प्रथमं किं चिन्तनीयं कार्यं कस्य भवति कार्योपयोगित्वं कार्याणां कार्योपयोगित्वं कुत्र वर्तते तापशमनम् अत्र कार्यं वा तापशमनं कस्य भवति चन्द्रस्य भवति वा तर्हि अत्र किं स्यात् यदि परिणामः अङ्गीकृतः तर्हि चन्द्रस्य प्राधान्यं न स्यात् चन्द्रस्य प्राधान्यं न स्यात् तर्हि कथम् अर्थः कर्तव्यः एव वक्तव्यं चन्द्र इव यद् मुखमस्ति तद् सः मुखचन्द्रः इति अर्थः कर्तव्यः। तत्रापि अयं पक्षः दृगब्जेन इत्यत्रापि दृक् अब्जमिव इति क्रियताम् दृक् अब्जमिव यदि क्रियते तर्हि दृगब्जेन इत्यत्र क्लेशो नास्ति अब्जमिव विद्यमानदृशा वीक्षते इति प्रश्नः कृतः परन्तु तत्र कुतः तथा न कृतः दृगब्जेन इत्यत्र कुतः तथा अर्थः कर्तुं न शक्यः आसीत् केवलं दृशा वैशिष्ट्यमस्ति खलु स्मर्यते तदेव क्षणं तु क्षणस्य विषये एव इदानीं चिन्ता क्रियते परिणामः यदि अपेक्षते चेदेव तत्र परिणामालङ्कारः क्रियार्थः सः परिणामः अपेक्षते तत्र तावत् वीक्षते इति वीक्षणरूपक्रिया तत्र साक्षात् अब्जस्य सम्बन्धः नाम योग्यता नास्ति इति कृत्वा अब्जं दृगात्मना परिणतिम् अपेक्षते तादृशी स्थितिः नाम परिणतिः न वक्तव्या परिणतिः यदि अपेक्षते चेत् तत्र परिणामालङ्कारः तत्र मम प्रश्नः अस्ति तत्र कुतः दृग् अब्जमिव इति अर्थः न कृतः यदि त्वया अत्र चन्द्रः मुखमिव मुखं चन्द्र इव मुखचन्द्रः इत्यत्र मुखं चन्द्र इव इति क्रियते तर्हि तत्रापि दृग् अब्जमिव इति कृतं चेत् तत्र प्राथमिकं चेदेव दृश्यते तत्र तावत् यः प्रसन्नेन इति समानधर्मः निर्दिष्टः भूमिदं व्याघ्रावति सामान्या प्रयोगे इति सूत्रम् यत्र सामान्यधर्मः समानधर्मः नोक्तः तत्र पुरुषो व्याघ्रः इत्यादिवत् भूमिदं भवति समानधर्मप्रयोगे सति व्याघ्रादिवत् वक्तुं न शक्यते पुरुषव्याघ्रः इत्यत्र कथं विग्रहः पुरुषः व्याघ्र इव
परन्तु यत्र समानधर्मः उक्तः मेघश्यामलः इत्यत्र मेघैव श्यामलः कुतः तत्र तावत् पूर्व उपमानपदम् उच्यते अत्र तु उत्तर उपमानपदं भवति तत्र कः भेदः मेघश्यामलः इत्यत्र श्यामलरूपसमानधर्मः उक्तः तर्हि किं कर्तव्यं मेघ इव श्यामलः इति वक्तव्यं भवति पुरुषव्याघ्रः इत्यत्र समानधर्मः नोक्तः पुरुषः व्याघ्रः द्वयोः मध्ये कः समानधर्मः सः नोक्तः तथा च तत्र किं क्रियते पुरुषः व्याघ्र इव इति उपमानम् उत्तरे वर्तते उपमान उत्तरपद कर्मधारयः तथा च इदानीम् इदं वस्तुगत्या भवतां किञ्चित् भ्रमः उत्पादनीयः इति पृष्टः परन्तु तदपि ज्ञातव्यं प्रथमेन निरुक्तेन इत्यत्र दृक् अब्जमिव इति कुतः न स्यात् यदि प्रश्नः क्रियते यदि दृक् अब्जमिव इति अर्थः क्रियते तदानीं दृगब्जेन वीक्षते इत्यत्र क्लेशो नास्ति परिणतिः नापेक्षते तर्हि तत्र कारणम् उच्यते दीक्षितैः प्रसन्नेन इति समानधर्मः निर्दिष्टः वर्तते तर्हि प्रसन्नतायां दृगब्जयोः सादृश्यम् उक्तम् अतः समानधर्मः अस्ति इति कृत्वा अत्र दृक् अब्जमिव इति विग्रहः न कर्तव्यः कर्तुं न शक्यते यतः सामान्य अप्रयोगे एव उपमितं व्याघ्रादिभिः इति पाणिनिना निर्दिष्टमस्ति समानधर्मः तु अत्र उक्तः इति तत्र प्रदर्शितम् इदानीं प्रकृते मुखचन्द्रः इत्यत्र कथम् अर्थः कर्तव्यः समानधर्मः अस्ति कुत्र समानधर्मः अस्ति मुखचन्द्रयोः कः समानधर्मः सर्वत्रापि पुरुषव्याघ्रः इत्यत्रापि शूरः इत्यादि भवति खलु पुरुषव्याघ्रः इत्यत्र कः अर्थः यथा व्याघ्रः शूरः अयं पुरुषः वाचा वक्तव्यं समानधर्मः प्रसन्नेन इति शब्दप्रयोगः कृतः खलु वाचा मेघश्यामलः इत्यत्र श्यामलवर्णः तु समानधर्मः तर्हि सः शब्देन मम वाचा उक्तः चेदेव तत्र सामान्य अप्रयोगे इति खलु समानधर्मः तु भवत्येव यत्र कुत्रापि वा यत्र उभयोः मध्ये अस्माभिः इव शब्दप्रयोगः क्रियते तर्हि सादृश्यम् अवश्यं स्यात् परन्तु सः धर्मः उक्तः यदि स्यात् इति तत्रैव उच्यते सामान्य अप्रयोगे समानधर्मः न प्रयुक्तः स्यात् अत्रापि समानधर्मः न प्रयुक्तः खलु आह्लादकरात्वम् इत्यादिकं नोक्तं भवतु अग्रे गच्छामः वा कुतः इदं मया उत्पादितम् अत्र यद्यपि एवम् अस्ति प्रसन्न किं समानधर्मः नोक्तः इत्यादिकं परन्तु एतादृशपदानि अत्र मयूरवंशकादिगणे पठितानि वर्तन्ते अतः अत्र एवमेव वक्तव्यानि भवन्ति मुखमिव चन्द्रः इत्यादि वक्तव्यं चन्द्र इव इति वक्तुं न शक्यते मुखमेव चन्द्रः तर्हि चन्द्रस्य अत्र प्राधान्यं भवति चन्द्रस्य प्राधान्यं भवति तर्हि चन्द्रः तापशमनं करोति खलु परिणतिः नापेक्षते खलु तर्हि मुखचन्द्रः तापं शमयति किमस्ति अत्र तापं शमयति तर्हि अत्र तापशमनकर्मणि चन्द्रः तु समर्थः एव तर्हि कुतः अत्र परिणतिः अपेक्षते इति सन्देहे जाते तत्र द्वितीयं पद्यं तैः यथा वा इति उदाहरणं दत्तं पुराणस्य परिणामालङ्कारस्य मन्यते वा स्मर्यते अवश्यं तीर्त्वा भूदेशमौलि सजममरध्वनिम् आत्मना सोततीयः तस्मिन् सौमित्रिमैत्रीमयम् अयम् उपकृतवान् आतरं नाविकाय एकः श्लोकः तत्र तमिळ्भाषायां वदामि கூலி கொடுத்தார் ஆதரம் நாவிகாய் தத்தவான் குகனுக்கு என்ன பண்ணார் சௌமித்ரி மைத்ரீம் அயம் ராமஹா ஆதரம் தத்தவான் லட்சுமணனுடைய நட்பாகிய கூலியை கொடுத்தார் அப்படின்னு சொல்லிட்டு இங்க பரிணாமாலங்காரம் எங்க வருது உபகிருதவான்னு இருக்கு ஆதரம் தஸ்மை சௌமித்ரி மைத்ரி மயம் உபகிருதவான் ஆதரம் நாவிகாய நாவிகனுக்கு கூலி கொடுக்கறது உபகாரமா இல்லையா
போட்டு ஓட்டுனா உங்களுக்கு இந்த பக்கத்துல நமக்கு அக்கறை கொண்டு சேர்க்கலாம். சேர்த்தோடனே நீங்க ஒரு 10 ரூபா கொடுக்குறேன் அப்படின்னா அது அந்த உபகாரமா இல்லையே. ஸோ அப்போ ஆதரம் உபகிருதவான் அப்படிங்கிற இடத்துல பரிணாமம் தேவைப்படுறது. எப்படி இங்க சந்திரஹா ஸ்தாப் சுமயதி சொன்னா பரிணாமம் தேவைப்படல. ஏன்னா சொதா சந்திரனுக்கு என்ன சாமர்த்தியம் உண்டு? தாபசமன காரியம் உண்டு. இப்ப அங்க உபகாரம் அப்படிங்கிறது ஆத்திரத்துக்கு உண்டு. உபகரணம் உபகாரம் பண்றதுங்கிற சாமர்த்தியம் ஆத்திரத்துக்கே உண்டு. அப்ப இங்க பரிணாம அலங்காரம் வேண்டாமே அப்படின்னு ஒரு கேள்வி கேட்டு என்ன பண்ணார்? இல்லப்பா, பொதுவாக கூலி கொடுத்தா அது உபயோகம் தான் எல்லாருக்குமே. ஆனா இந்த நாவிகன் இருக்கானே, யாரு? குஹன்னு சொல்லக்கூடிய நாவிகன் இருக்கானே, இவன் இந்த பைசாவை எதிர்பார்த்து வரல, நட்பை எதிர்பார்த்து வரான். அதனால சௌமித்ரி மைத்ரி மயம் ஆதரங்கிற இடத்துல என்ன பண்ணும்? இந்த ஆதரம் சௌமித்ரி மயமாக மாறணும். சௌமித்ரி மைத்ரி மயமாக மாறி அவனுக்கு உபகாரமாக ஆகுது. ஏன்னா உபகாரத்தை எதிர்பார்க்கக்கூடியவன் பைசாவால உபகாரத்தை எதிர்பார்க்கல, அவனுடைய ஃப்ரெண்ட்ஷிப்பை தான் எதிர்பார்க்கிறான். அப்படின்னு அந்த இடத்துல அந்த நாவிகனுடைய உபகாரம் ஆதரத்தினால இல்லை, அப்து சௌமித்ரி மைத்ரியா ஏவ பவதி. அதஹ ஆதரம் விஷயி விஷயாத்மனா மைத்ரி மயேன பரிணதிம் அபேட்சதே அப்படின்னு இந்த பரிணாம அலங்காரத்தை வெறும் சப்தத்தை மட்டும் வாங்கிக்கூடாது, அந்த இடத்தையும் வச்சுக்கணும். இங்க தாபசாமியதி அப்படிங்கிற இடத்துல தாபசமனம் எந்த தாபசமனம்? வெயிலா இருக்கு சார், சைத்திர மாசம், வெயிலா இருக்கு, கொஞ்ச நேரம் அப்படி வீட்டுல போய் உட்கார்ந்தா சில்லுன்னு இருக்கும் அப்படிங்கிற தாபசமனம் இல்லை. முகச்சந்திரத்தினால தாபசமனம் ஏற்படுறதுன்னு வர்ணிக்கிற இடத்துல அவளுக்கு நாயிகாவுடைய தாபசமனம், அவன் தாபம் எதனால ஏற்படுறது? விரகத்தினால ஏற்பட்ட தாபசமனம். அந்த தாபசமனத்துக்கு சந்திரன் காரணமா இருக்க முடியாது, இன்னும் உத்தீபகனம். அதனால சந்திரஹா தாபம் சமயத்து இல்லை, உத்தீபயது. அப்ப சந்திரபலம் என்ன ஆகணும்? சந்திரஹா விஷயாத்மனா முகரூபேன பரிணதிம் அபேட்சதே. முகத்தை பார்த்துட்டாங்கன்னா தாபசமனம் ஆயிடும். சுகந்தலைக்கு துஷ்யத்தோட முகத்தை பார்த்தோன்னு என்னாச்சு? தாபசமனம் ஆயிடும். அது வரைக்கும் எனக்கு அதை போட, இதை பண்ணு, அதை பண்ணு, அதை பண்ணுன்னு வேலை வாங்கிட்டு இருந்தா பிரியமதான சொல்லியாது இல்லையா? துஷ்யந்தனம் வந்துட்டான்னு தெரிஞ்ச உடனே என்னாச்சு? சோ அந்த இடத்துல தகுந்த மாதிரி அது புரிஞ்சுக்கணும். முகச்சந்திரஹான்னு சொல்ற இடத்துல சந்திரஹா தாபசமம் எத்தையே பொறுமே. முகச்சந்திரஹா சொல்லும்போது இந்த தாபம் இல்லை, சாதாரண சூட இங்க சொல்லலை அப்படிங்கிறது புரிஞ்சு. அதனால இங்க என்ன வேண்டியிருக்கு? சந்திரஸ்ய தாபசமனத்துவம் சாமானிய சமனத்துவம் விபத்தி, பரந்து விரகிஞாக தாபசமனம் தாவது சந்திரேன கர்த்தும் ந சக்யதே இதி கிருத்வா சந்திரஹா முகரூபேன பரிணதிம் அபேட்சதே இதி கிருத்வா अत्र परिणामालङ्कारः तत्रापि विषयविषयिनोः चन्द्रमुखयोः सादृश्यं अस्ति। किं सादृश्यं? तापशमनत्वरूपसादृश्यं। परन्तु तत् तापशमनं तावत् किं पात्रविशेषेण विद्यते। अन्येषां दिनानां तापशमनं तस्य वर्तते चन्द्रस्य, विरहिण्यादीनां तापशमनं तावत् मुखस्य वर्तते। तर्हि तापशमनरूपकर्मणि उभयोः सामर्थ्यमस्ति। अग्रे किमिदं मुखम उदाहो चंद्रः इति संदेहः। इदं किं मुखम उदाहो चंद्रः? तर्हि एवम् इति सन्देहः क्रियते, तत्रापि किं कारणमस्ति? तादृश्येनैव अतः चन्द्र किं स्मरणालङ्कारः, सन्देहालङ्कारः, भागवतालङ्कारः द्वयमपि तादृशमूला स्यात् इति उक्तम्। अस्तु, अनन्तरं चन्द्र इति चकोराः तन्मुखमनुधावन्ति इति भ्रान्तिमा। चंद्र इति चकोरः, चकोरपक्षिणः त्वन्मुखम् अनुधावन्ति। कुतः अनुधावन्ति? चन्द्रः इव अयं चन्द्रः इति मत्वा नायिकायाः मुखं दृष्ट्वा चन्द्रः एव इदानीं गृहे वर्तते इति चकोरपक्षिणः अत्र आगताः अनुधावन्ति इति ज्ञातवान्। चन्द्र इति चकोराः कमलमिति चञ्चलिताः त्वन्मुखे रज्जन्ति इति उल्लेखः। उल्लेखालङ्कारः बहुदोल्लेखात् उल्लेखालङ्कारः एकस्य उल्लेखयिष्यते इति। तर्हि एकस्य मुखस्यैव चन्द्रत्वेन एवं कमलत्वेन च अत्र किम् उल्लेखः कृतः इति कृत्वा अत्रापि सादृश्यं मम उपमा कारणभूता वर्तते। चन्द्रोऽयं न मुखम् इति अपण्णवः। किं वदति? चन्द्रः इति न मुखम्। एवमेव नूनं चन्द्रः इति उत्प्रेक्षा चन्द्रोऽयम् इति अतिशयोक्तिः।
तत्र उभयत्रापि चन्द्रः चन्द्रः इत्येव अस्ति तत्र कुतः उत्प्रेक्षा अत्र कुतः अतिशयोक्तिः भोः नूनं चन्द्रः इत्यत्रापि चन्द्रोऽयम् इत्यत्रापि चन्द्रशब्दः एव अस्ति तर्हि कुतः अत्र उत्प्रेक्षा इति उच्यते तत्र तु अतिशयोक्तिः उभयत्रापि अतिशयोक्तिः भवतु कुत्र सम्भावना विद्यते चन्द्रः चन्द्रः इति सम्भावना क्रियते तत्र चन्द्रे प्रायः चन्द्रे एव तादृशमेव अस्ति इति इमेजिनेशन् क्रियते कुत्र अत्र नाम उत्प्रेक्षायाम् अतिशयोक्त्यां सन्देहः अवश्यं विधाय चन्द्रः इति निश्चयः अस्ति अत्र अत्र तु निश्चयः नास्ति तावत् अतिशयोक्त्याम् अयं चन्द्रः इति निश्चयः अत्र तावत् निश्चयः नास्ति अनिश्चये सति सन्देहालङ्कारः खलु यदि सन्देहः निश्चयः नास्ति तर्हि सन्देहः मया एव अत्र तु निश्चयः अस्ति अत्र निश्चयः नास्ति यदि निश्चयः नास्ति तर्हि सन्देहः कः भेदः कः भेदः एव विषयाय अपेक्षते मातुं नाम एवम् इदानीं उत्प्रेक्षालङ्कारस्य विषये उच्यते खलु उत्प्रेक्षालङ्कारे तादात्म्यसम्बन्धः इत्यादि उच्यते भवतु तत्र तादात्म्यमपि अस्ति वा उत्प्रेक्षायाः लक्षणं किम् भावनास्य उत्प्रेक्षा तावदेव भावनास्य उत्प्रेक्षा जातं लक्षणं तु जातं भेदः उच्यते वस्तुहेतुफलात्मना उत्तानुत्तानता इत्यादिकं तु भेदः उच्यते तया रूपके एव तादृरूप्यं अभेदः इति रूपकालङ्कारस्य विषये अत्र नियमः क्रियते तर्हि सन्देहः उत्प्रेक्षयोः भेदः अत्रापि सन्देहः अस्ति तत्रापि सन्देहालङ्कारे सन्देहः एव एवं करणेन न्यायते भोः अर्थः तु अवगतः इदानीं पुनः त्वया न्यूनं चन्द्रः खलु एतद्भवतु प्रश्नः इदानीं प्रश्नस्य साक्षात् उत्तरं सन्देहे उत्प्रेक्षायां च को भेदः यतः इदानीम् एकत्र अतिशयोक्त्यलङ्कारस्य विषये निश्चयः अत्र अस्ति अत्र तु नास्ति इति उक्तं निश्चयः अत्र अस्ति अङ्गीक्रियते यदि निश्चयः नास्ति तर्हि सन्देहः तर्हि सन्देहः यदि भवति तर्हि सन्देहालङ्कारः खलु अत्र कुतः उत्प्रेक्षा इति उच्यते तर्हि सन्देह उत्प्रेक्षयोः मध्ये ईषद् भेदः अस्ति सः भेदः एव इदानीं सन्देहे तत्रापि वस्तु भवति धूमस्तोमं दमश्शङ्के इति उच्यते उत्प्रेक्षायां धूमस्तोमं समशङ्के तर्हि उक्तविषया सा वस्तु तत्र उक्तमस्ति सन्देहालङ्कारः एवमस्ति खलु पङ्कजं वा सुधांशुर्वा इत्यस्माकं तु न निर्णयः तर्हि पङ्कजं वा सुधांशुर्वा इति निश्चयः न जातः इति सन्देहः क्रियते वस्तु उक्ता इत्युक्ते कः अर्थः अवश्यं जानाति उत्प्रेक्षायां जानाति वा उत्प्रेक्षया संभावना नाम का सन्देहो नास्ति वा संभावना तर्हि संभावना सन्देहयोः का भेदः इदानीम् उत्प्रेक्षा कृत्यते संभावना एव क्रियते किञ्चित् अग्रे आगतं तर्हि संभावना सन्देहयोः कः भेदः सन्देहालङ्कारे
किमिदं मुखम् उतावत् चन्द्रः मुखं वा चन्द्रः वा इति विषयद्वयं तत्र अस्ति। तत्र केवलं चन्द्रे एव स्मर्यते किञ्चन पदार्थं दृष्ट्वा चन्द्रे एव तर्हि यत्र विषयद्वयं विप्रयसदेहः वा इदं चन्द्रः शब्दप्रयोगं भवतु प्रश्नः सन्देह उत्प्रेक्षयोः अथवा सम्भावना सन्देहयोः मध्ये ईषद्भेदः अस्ति इति अङ्गीक्रियते यतः तत्तु निश्चितमस्ति सन्देहालङ्कारः भिन्नः उत्प्रेक्षालङ्कारः भिन्नः इदानीं प्रश्नस्य सारः कः भवद्भिः किं चिन्त्यते अत्र कुत्र भेदः अस्ति इति अवगतं यतः तत्र तावत् नूनं चन्द्रः इत्येव उक्तमस्ति चन्द्रः मम दृष्ट्या तावत् चन्द्रः इति अत्रापि उक्तं किम् अनन्तरम् अतिशयोक्त्यां चन्द्रोऽयम् अयं शब्दः प्रयुक्तः तत्र शब्दः अयं चन्द्रः इति नोक्तः नूनं चन्द्रोऽयम् इति उच्यते चेत् वस्तुगत्या नूनम् इत्यत्र अस्माभिः निश्चयेन इति अर्थः क्रियते सामान्यतया नूनम् इति उच्यते चेत् कः अर्थः निश्चयः एव दृढतया उच्यते नूनं सः गच्छति खलु नूनं नाम निश्चयेन बहुत्र काव्येषु एवं पठ्यते अस्माभिः तर्हि नूनम् इत्यस्य अर्थः यदि पश्यन्ति चेत् कोशे तर्हि नूनं नाम निश्चयः इत्येव निश्चयेन तर्हि नूनं चन्द्रोऽयं कः अर्थः अयं निश्चयेन चन्द्रः अतिशयोक्त्यां चन्द्रोऽयं निश्चयेन चन्द्रः तर्हि यदि सामान्यतया यदि पश्यामि नूनं चन्द्रः निश्चयेन चन्द्रः इति कथने चन्द्रोऽयम् इति कथने च कोऽपि भेदः न दृश्यते परन्तु सामरन्दः वदति सः एवं पठनीयं काकुः अपेक्षते नूनं चन्द्रः चन्द्रोऽयं तत्र तु स्ट्राङ्ग् कर्तव्यम् अत्र तु सन्देहः उत्पादनीयः नूनं चन्द्रः तथा पठित्वा सः नूनं तदा सः पुनः तदेव करोति ध्वनिव्यत्यासं कृत्वा तत्र भेदः अस्ति इति वदति मम प्रश्नः तर्हि ध्वनेः भेदः भवतु नूनं चन्द्रः इति इच्छतां नाम तर्हि तत्र विषयः कः सन्देहः अस्ति इति तया उच्यते यदि सन्देहः अस्ति तर्हि सन्देहालङ्कारः भवतु सन्देहस्य उपेक्षायाः च कः भेदः इति आगतं खलु सर् उत्प्रेक्षामस्ति तत्र सम्भावना अस्ति यतः सम्भावना नाम का सम्भावनायाः अर्थः इति अवगतश्चेत् इदानीं सम्भावनापर्यन्तम् आगतं सम्भावना नाम का सम्भावना नाम तस्य स्वरूपं किम् कार्यानन्तरं कवर् मध्ये संस्थाप्यते एकतरकोटिसंशयः सम्भावना संशयः एकस्मिन् पक्षे एव संशयः स्यात् सन्देहः अस्ति सन्देहो नास्ति इति सन्देहः वर्तते परन्तु तद् किञ्चित् अग्रे आगतं मया पुनः यदा प्रश्नः कृतः तदानीं तद् दूरीकृतं सन्देहे तावत् अर्धांशः भवति अत्र तु 90% भवति 90-10 अत्र सन्देहः भवति 90% कन्फर्म् 10% सन्देहः भवति डौट् भवति तत्र तावत् 50-50 भवति स्थाणुर्वा पुरुषो वेति अयं पुरुषो वा स्थाणुर्वा यदा निश्चलरूपेण सः तिष्ठति पुरुषः इति भाति परन्तु निश्चलत्वं दृष्ट्वा अयं स्थाणुर्वा पुरुषो वा तर्हि पुरुषपक्षे सः पुरुषः एव परन्तु स्थाणुर्वा इति सन्देहः वर्तते तर्हि एकस्मिन् पुरुषं दृष्ट्वा एव स्थाणुर्वा इति प्रश्नः क्रियते अत्रापि मुखं दृष्ट्वा चन्द्रः नूनं चन्द्रः इति उच्यते
उभयत्र तत्र समानता वर्तते, परन्तु अतः एव सन्देहे उभयता भवति इति न। नाम अत्रापि मुखं दृष्ट्वा चन्द्रः नो इति पृच्छति सः, परन्तु कः भेदः सन्देहसम्भावनयोः मध्ये? सन्देहे तावत् उभयकोटिप्रवेशः स्यात्। यदा स्थाणुः वा इति पृच्छति तत्र सः पुरुषः नास्ति इति भवति। यदा पुरुषः वा इति प्रश्नः तदानीं स्थाणुर्नास्ति इति भवति। अत्र तावत् तथा नास्ति, एकतरकोटिसंशयः। पुरुषं दृष्ट्वैव स्थाणुर्वा अयम् इति पृच्छति, तावदेव। स्थाणुर्वा पुरुषो वा इति अन्यतरसंशयः तत्र नागच्छति, एकतरकोटिसंशयः एव भवेत्। तर्हि चन्द्रः किं तावदेव, मुखं दृष्ट्वा किं चिन्तयति? अयं चन्द्रः उत मुखम् इति प्रश्नः नास्ति। मुखं दृष्ट्वा चन्द्रः किं, चन्द्रो नु नुं चन्द्रः इत्यादि तत्र किं सन्देहः भवति। निश्चयः न जातः, परन्तु सन्देहः कुत्र? चन्द्रविषयिनी एव संशीतिः, न तु मुखविषये। अवगतं वा? मुखं दृष्ट्वैव इदानीं भ्रमात्मकस्थले उच्यते खलु, किं शुक्तिकां दृष्ट्वा रजतं वा इति। तर्हि सः शुक्तिं दृष्ट्वा रजतम् इत्येव चिन्तयति, न तु शुक्तिर्वा रजतं वा इति। यदि एवं चिन्ता स्यात् तर्हि तस्य प्रवृत्तिः न स्यात्। तदावत् अतः एव एवं भ्रमे अपि एवमेव वर्तते। भ्रान्तिमदलङ्कारे एवं सन्देहालङ्कारे च कः भेदः तदपि ज्ञापयति। सन्देहालङ्कार भ्रान्तिमदलङ्कारे कः भेदः? सन्देहालङ्कारे प्रवृत्तिः न स्यात्। यावत् संशयस्य निवृत्तिः न जाता तावत् प्रवृत्तिः न स्यात् खलु। केवलं सन्देहः एव तिष्ठति। इदानीं निश्चयः न जातः। अयं पुरुषः इति ज्ञायते चेत् आह्वानं भवति। स्थाणुः अस्ति चेत् इति यदि निश्चयः जायते तर्हि आह्वानं न क्रियते। परन्तु इदानीं सः न आह्वानं करोति, न वा आह्वानं मास्तु इत्यपि न चिन्तयति। कुतः? सः स्थाणुर्वा पुरुषो वा इति सन्देहस्य निरासः न जातः। परन्तु भ्रान्तिमति किं भवति? निश्चयः जायते, निश्चयं कृत्वा अनन्तरं तस्य बाधत्वं यदा जायते तदानीं भो मया स्थाणुः इति मत्वा त्यक्तम् अथवा पुरुषः इति मत्वा आगतः इति तदनन्तरं भ्रान्तिः अनुभूयते। इदं ज्ञानं भ्रमात्मकं ज्ञानम् इति यदा बाधा जायते तदानीमेव। तत्तु सामान्यतया वर्तते। अलङ्कारे तावत् अस्माभिः तत् अनुभूयते। अलङ्कारे तावत् तेनैव अनुभूयते तेन तस्य ब्रह्मव्यवहारं दृष्ट्वा उन्मुखम् अत्र उच्यते खलु। किम् उक्तम् अत्र? चञ्चरीकचकोरः अनुधावन्ति, चन्द्र इति चकोराः त्वं मुखम् अनुधावन्ति इति चकोरपक्षिणां भ्रान्तिः अस्माभिः किं क्रियते? अनुभूयते। तैः किं चिन्त्यते? चन्द्रः इत्येव नायिकायाः मुखं चन्द्रः इत्येव चकोरपक्षिभिः अनुधावनं क्रियते। परन्तु अस्माभिः चिन्त्यते ओ चकोराः इदानीं भ्रान्ताः वर्तन्ते खलु। तर्हि तत्र तु प्रवृत्तिः, कार्यप्रवृत्तिः स्यात्। अत्र तावत् निश्चयः सर्वथा न जातः उत्प्रेक्षायाम् एकतरे। परन्तु स्थाणुर्वा पुरुषो वा इति न, अयं पुरुषो वा तावदेव। दूरे तिष्ठन् देवदत्त इव आभाति इति प्रयोगः क्रियते। देवदत्तः इव इत्युक्ते देवदत्तो वा अन्यो वा इति न, தேவதத்தம் தோன்றது அப்படின்னு அவ்வளவுதான். இன்னொரு பக்கம் சந்தேகமே வராது. ஆனா இதுவும் ஏன் அப்ப ஒரு பக்கம் தான் இப்ப சந்தேகம் இல்லையே, நிவர்த்தி தானே. நான் இல்ல தீர்மானம் பண்ணல. ஏன் தீர்மானம் பண்ணல அப்படின்னு நம்ம ஏன் சொல்றோம்னா ஆதித்ய பிரவர்த்திக்கல. தேவதத்தம் தான் தீர்மானம் பண்ணி தேவதத்தா இங்க வாப்பா அப்படின்னு கூப்பிடல, அது தேவதத்தம் தானே அப்படின்னு சந்தேகத்துலாம் நிற்கிறான். சரியா? ஆனா இங்க என்னாச்சு? சந்திரஹா நூனம் சந்திரஹா அப்படிங்கிற இடத்துல என்ன இருக்கு? அயம் சந்திரோயம் அப்படின்னு இடத்துல அழுத்து படிக்கணும். அது அபியாச வழக்கெல்லாம் என்னாச்சு? சந்திரோயம் அப்படின்னு அழுத்தணும். நூனம் சந்திரஹா அப்படின்னு சொல்லிக்க மாட்டோம். நூனம் சந்திரஹா அப்படின்னு படிச்சா சந்தேகம் இருக்குன்னு அர்த்தம். சரியா? அதோட ஒரே விஷயம், அதுக்காக எதுக்காக சொல்றோம், பொதுவாக இந்த உத்ரேட்சால் என்ன பண்ணுவோம், ரெண்டுத்தையும் சொல்றது உண்டு இல்லையா? ரெண்டுத்தையும் சொல்லி உத்ரேட்ச சொன்னா சமமே இல்லை நமக்கு. தூமஸ்தவம் தமசங்கே அப்படின்னு சொல்றது சந்தேகம் சமம் இருக்காது. இங்க வெறும் சந்திரஹா தானே சொல்லியிருக்கு. அதிசயோக்தியும் அத்தியவசாயம் அங்கேயும் விஷயி மட்டும்தான் இருக்கும், விஷயம் இருக்காது. இப்போ ரெண்டு இடத்துலையும் விஷயம் தானே இருக்குதுதான் என்னோட கேள்வியா இருந்தது.
அப்புறம் இவன் வேற ஏதோ ஆரம்பிச்சான். இது வந்து நிச்சயம் இருக்கு, இங்க சந்தேகம் இருக்குன்ட்டு. சரி. இப்ப என்னாச்சு, நூனம் சந்திரஹா என்ன பண்ணிட்டார், நூன சப்தம் கொடுத்துருக்காரு. உத்பிரேக்ஷா व्यञ्जक शब्दம், அது சிம்பிளா சொல்லிட்டா முடிஞ்சு போச்சு. நூனம் சந்திரஹா இत्यत्र कथम् उत्प्रेक्षा भवति, अत्र सन्देहात् निश्चयः इत्यादिकम् मास्तु. नूनम् इत्यादि शब्दाः उत्प्रेक्षाः व्यञ्जकशब्दाः तावत्. अन्ये संज्ञे ध्रुवं प्रायः नूनम् इत्येवमादिभिः उत्प्रेक्षा विद्यते, अतः नूनं चन्द्रः। अस्तु। अनन्तरं मुखेन चन्द्रकमले निर्जिते इति तुल्ययोगिता। चन्द्रकमले मुखेन निर्जिते तुल्ययोगिता। तुल्ययोगितायाः अर्थं भवति प्रष्टव्यम्। अस्तु, तर्हि चन्द्रकमले, चन्द्रकमलम् इदं द्वयमपि अप्रस्तुतम्। प्रस्तुतानाम् वर्ण्यानाम् इतरेषां वा धर्मैक्यं तुल्ययोगिता। केवलं वर्ण्यानां मध्ये धर्मैक्यं वक्तव्यम् अथवा केवलम् अवर्ण्यानां मध्ये धर्मैक्यम् इति उच्यते तर्हि तुल्ययोगिता इति अलङ्कारः। तथा च अत्र चन्द्रकमले निर्जिते इति निर्जयरूप धर्मः चन्द्रे कमले च वर्तते इति अवर्ण्यानाम् एकधर्मता निरूपिता इति कृत्वा अत्र तुल्ययोगिता भवतु। तत्रापि उपमा वर्तते, सादृश्यमस्ति। मुखेन चन्द्रकमले कथं निर्जिते, चन्द्रकमल सादृश्यं मुखे वर्तते, इतोपि अधिकतया अस्ति इति कृत्वा मुखेन चन्द्रकमले निर्जिते इति उक्तम्। अनन्तरं निशिचन्द्रः तन्मुखं च दृश्यते इति दीपकम्। तुल्ययोगिता दीपकयोः इयानेव भेदः। कः भेदः, वर्ण्यानाम् इतरेषां वा इति वाकारेण केवलं वर्ण्यानां धर्मैक्यम् अथवा केवलम् अवर्ण्यानां धर्मैक्यं यदि स्यात् तर्हि तुल्ययोगिता। वर्ण्यानां वदन्ति वर्ण्यावर्ण्यानां धर्मैक्यं दीपकं कुतः। दीपकालङ्कारे वर्ण्यावर्ण्यानां धर्मैक्यं यदि स्यात् तर्हि तत्र दीपकम् इति। अत्रापि निशिचन्द्रः त्वन्मुखं च शुष्यति। रात्र्यां चन्द्रः एवं तव मुखं च सन्तोषम् उत्पादयति इति दीपकालङ्कारः। तर्हि अत्र चन्द्रः तावत् अप्रस्तुतः, मुखं तावत् प्रस्तुतम्। उभयोः अत्र हृष्यति इति धर्मे ऐक्यत्वम् उक्तम् इति दीपकालङ्कारः। त्वन्मुख एवाहं रज्यामि चन्द्रे एव चकोरः रज्यते इति प्रतिवस्तूपमा। प्रतिवस्तूपमा इत्यादि अलङ्काराः वाक्यालङ्काराः भवन्ति। तर्हि प्रतिवाक्यं प्रतिवस्तु उपमा भवति। एवञ्च अत्र त्वन्मुखे एव अहं रज्यामि, इदम् एकं वाक्यं। तव मुखे एव अहं रञ्जनं करोमि, चन्द्रे एव चकोरः रज्यते। एवञ्च अत्र प्रतिवस्तूपमा वर्तते इति कृत्वा अत्रापि उपमा वर्तते। किञ्च दिवि चन्द्रः भुवि त्वन्मुखम् इति दृष्टान्तालङ्कारः। यथा दिवि चन्द्रः भाति तथा भूमौ तव मुखं। दृष्टान्तालङ्कारस्य लक्षणं सामान्यं भवति। किं चेद्बिम्बप्रतिबिम्बत्वं तावदेव। बिम्बप्रतिबिम्बभावत्वं यत्र अस्ति तत् दृष्टान्तालङ्कारः। अनन्तरं पश्यन्तु, मुखं चन्द्रश्रियं बिभर्ति इति निदर्शना। निष्कलङ्कं मुखं चन्द्रात् अतिरिच्यते इति व्यतिरेकः। त्वन्मुखेन समं चन्द्रः निशासु दृश्यते इति सहोक्तिः। अनन्तरं मुखं नेत्राङ्गरुचिरं स्निग्धज्योत्स्नोपशोभितम् इति समासोक्तिः। अब्जेन सदृशं वक्त्रं हरिणा हिरसक्तिना इति श्लेषः। मुखस्य पुरतश्चन्द्रो निष्प्रभा इति अप्रस्तुतप्रशंसा। एवं पश्यन्तु, सर्वत्रापि उपमा वर्तते। सर्वत्रापि एते सर्वेपि अलङ्काराः उपमाधारिताः, नाम सादृश्य आधारिताः भवन्ति इति कृत्वा एवम् उक्त अनेक अलङ्कार विवर्तवती इयम् उपमा। विवर्तं नाम विस्तारः अथवा परिणामः। वेदान्तिभिः विवर्तवादः उच्यते। परिणामवादः विवर्तवादः। परिणामवादः विवर्तं नाम तस्यैव रूपान्तरं। किमुच्यते, परिणामः विवर्तः भवतु। तर्हि विवर्तवती इयम् उपमा। पतितं चित्रं विश्वं ब्रह्मज्ञानादिवोपमज्ञानात् ज्ञातं भवति इत्यादौ निरूप्यते निखिलभेदसहिता सा। अत्र एकं तदिदं चित्रं विश्वम्, इदं चित्रं, चित्रालङ्कारः नाम अर्थालङ्कारः इत्यर्थः। यथा वेदान्तिभिः सर्वं एकज्ञानेन सर्वज्ञानं भवति इति उच्यते खलु। एकज्ञानेन सर्वं विज्ञातं भवति इति उपनिषदि। इदम् एकं यदि ज्ञातं चेत् सर्वं विज्ञातं भवति। कथं भवति इति न ज्ञायते, परन्तु तत्र एकम् उदाहरणम् उच्यते। यदि मृत् ज्ञायते तर्हि घटः, सर्वे मृत् पदार्थाः, मृदि जाताः सर्वे पदार्थाः ज्ञायन्ते।
दीपः भवतु, घटः भवतु, कुलालः किं कपालः भवतु, किं वा भवतु, सर्वे मृण्मयाः, सर्वे पदार्थाः मृण्मयाः। तर्हि मृत् ज्ञायते चेत् सर्वे पदार्थाः मृदः उत्पन्नाः सर्वे पदार्थाः ज्ञायन्ते एव। तद्वत् यदि आत्मा ज्ञातश्चेत् सर्वं ज्ञातं भवति, सर्वं विज्ञातं भवति इति तत्र वाक्यम्। अतः ब्रह्मज्ञानात् विश्वमिव, ब्रह्मज्ञानेन यथा सर्वं विज्ञातं भवति तद्वत् उपमाज्ञानात् इदं चित्रं विश्वं चित्रं ज्ञातं भवति। यदि उपमालङ्कारः सम्यक् ज्ञायते तर्हि एते अलङ्काराः उपमायाः एव। मृत् नाम का इति ज्ञायते चेत् घटः ज्ञायते। यदा साकारेण भवति चेत् घटः इति नाम। एवम् अस्ति चेत् सः दीपः इति अगल्वलक् कोडं मडल् गिडल् तर्हि मृत् ज्ञातव्या। तद्वत् उपमा इति ज्ञायते तर्हि तेन ज्ञानेन सर्वं ज्ञातं भवति इति कारणेन निखिलभेदसहिता सा निरूप्यते। सम्पूर्ण भेदयुक्ता उपमा अत्र मया आदौ निरूप्यते इति प्रतिज्ञाप्यते। एवं दृष्ट्वा अग्रे उपमायाः लक्षणं सामान्यतया अस्याः तावत् एवं लक्षणम् आहुः।